श्रीगुरुभ्यो नमः। महाभाष्ये पस्पशाह्निकं पठामः। इतः पूर्वं ज्ञाने धर्मः उत प्रयोगे इति विषये विचारः कृतः। तत्र ज्ञाने धर्मः इति पक्षोपि साधुरेव इति अन्ते समर्थितं। तर्हि केवलप्रयोगे धर्मः भवति इति न साधितम्, अपितु यदि प्रयोगे अपशब्दः प्रयुज्यते, व्यवहारे अपशब्दः प्रयुज्यते, तदानीं स च व्यवहारः यदि याज्ञिकः वैदिकः व्यवहारः तदानीमेव पापं। लौकिकव्यवहारे पापं नास्ति इति साधितं। तेन किं भवति, लोकव्यवहारे अपशब्दप्रयोगः न दोषाय भवति। तत्र यर्वाणस्तर्वाणः इति ऋषयः दृष्टान्तत्वेन प्रदर्शिताः। ज्ञानपूर्वकं शास्त्रज्ञानपूर्वकं यदि प्रयोगः तदानीम् अत्यन्तम् अभ्युदयः इत्यपि प्रदर्शितम्। इतः परम् अनन्तरम् अन्यदधिकरणं व्याकरणाधिकरणम् इति नाम। इदानीम् एतावत्पर्यन्तं शब्दानुशासनम् इत्येव नाम गृहीतं, परन्तु शब्दानुशासनस्य व्याकरणम् इति नाम इति जानीमः, अथवा अस्य शास्त्रस्य व्याकरणम् इत्येव संज्ञा। व्याकरणशास्त्रेण किं क्रियते इति प्रश्ने शब्दानुशासनम् इति तत् नाम अन्वर्थं सत् व्याकरणशास्त्रस्य शब्दानाम् अनुशासनमेव कार्यम् इति प्रदर्शयति। परन्तु शब्दानाम् अनुशासनम् इति शब्दानुशासनशब्देन लभ्यते। अनुशासनं केन प्रकारेण अनुशासनं क्रियते इति चेत् तत्र व्याकरणशब्दविषये विचारः उपकुरुते। व्याकरणम् इत्यस्य व्याक्रियन्ते शब्दाः अनेन इति व्याकरणम् इति तस्य व्युत्पत्तिः। वि इति उपसर्गः, आङ् इति उपसर्गः, तदुपसर्ग द्वयपूर्वक कृ धातुः डुकृञ्करणे। तस्मात् वि आ कृ अन इति एकः श्रूयते। अन इत्ययम् आदेशः। कस्य स्थाने आदेशः इति पृष्टे ल्युट् इति प्रत्ययस्य आदेशः। ल्युट् इति प्रत्ययस्य कः अर्थः इति पृष्टे कारणम् अधिकरणम् इति एतदुभयमेव लुट् प्रत्ययस्य प्रसिद्धः अर्थः। एतदुभयमेव कारणं नाम साधकतमं करणम् इति प्रसिद्धं। धात्वर्थव्यापारं प्रति साधकतमं यत् अस्ति तदेव करणम्। वि आ कृ अन इति ल्युट् स्थानिकः। ल्युट् इत्येव वस्तुतः प्रत्ययः। तस्य करणम् अर्थः इति इदानीम् उक्तं। तर्हि वि आ कृ इति विद्यते किल धातुभागः, तस्य व्याकृतिः इति एकः व्यापारः अर्थः। व्याकृतिः इत्यस्य कः अर्थः इति पृष्टे प्रकृतिप्रत्ययविवेचनम् अथवा विवेचनं। व्याकरणं नाम व्याकृतिः नाम विवेचनं, व्याकृतिः नाम पृथक्करणम् इति एवं व्याकृ इति भागस्य अर्थः। इदानीम् अन इति ल्युट् प्रत्ययस्य तावत् करणमर्थः। एवञ्च व्याकृतिक्रियायां यत् साधकतमं करणं विद्यते तदेव व्याकरणम् इति उच्यते। एवञ्च अस्य शास्त्रस्य किमर्थं व्याकरणम् इति नाम इति पृष्टे व्याकृतिक्रियायाम् इत्युक्ते प्रकृतिप्रत्ययविवेचनक्रियायाम् अथवा
असाधुशब्देभ्यः साधुशब्दानां पृथक्करणम् इति या क्रिया विद्यते तादृशपृथक्करणक्रियायां यत् साधकतमं करणं विद्यते तत् शास्त्रं व्याकरणम् इति एवमेव प्रसिद्धिः विद्यते। भवतु व्याकरणशब्देन किम् उच्यते? व्याकरणशब्दस्य विग्रहः प्रदर्शितः, अर्थः उक्तः। वस्तुतः व्याकरणशब्देन कः पदार्थः निर्दिश्यते लोके इति अत्र अस्मिन् अधिकरणे विचारः। अथ व्याकरणम् इत्यस्य शब्दस्य कः पदार्थः, कः वाच्यार्थः इत्यर्थः। प्रथमपक्षः सूत्रम् इति। सूत्रं नाम किं? वयं किं चिन्तयामः? अष्टाध्यायी इति पाणिनिपठितग्रन्थः विद्यते, पाणिनिकृतग्रन्थः विद्यते। तत्र वृद्धिरादीच् इति एकं सूत्रम्, अदेङ्गुणः इति एकं सूत्रम्, इको गुणवृद्धिः इति एकं सूत्रम्, एवं रीत्या बहूनि सूत्राणि सन्ति। अ इति अन्तिमं सूत्रम्, एवं बहुसूत्रगर्भितः अष्टाध्यायी इति एकः ग्रन्थः इति वयं व्यवहरामः। वस्तुतः व्यवहारे यद्यपि तथा अस्ति, वास्तविकविषयः अयमस्ति, अष्टाध्याय्याम् एकमेव सूत्रमिति। यथा वा लोके तन्तु विद्यते, सूत्रमिति तन्तु वदामः, तत्र तन्तु आरम्भप्रभृति अवसानपर्यन्तम् एकरूपमेव यथा विद्यते, तद्वत् वृद्धिरादीचित्यारभ्य अ इति सूत्रपर्यन्तं सम्पूर्णम् एकमेव सूत्रम्। अतः अष्टाध्याय्यां कति सूत्राणि सन्ति इति पृष्टे वस्तुतः एकं सूत्रम् अस्ति इत्येव वक्तव्यम्। एवञ्च मध्ये मध्ये वृद्धिरादेच् अदेङ्गुणः इति बहूनि वाक्यानि सन्ति किल, एतेषां किं नाम इति पृष्टे एतेषां योगः इति नाम। वृद्धिरादेच् इति एकः योगः, अदेङ्गुणः इति योगः, इको गुणवृद्धि इति योगः, एवं एते सर्वेपि योगाः। अयं वास्तविकः विषयः। परन्तु व्यवहारे योगम् अपि वयं सूत्रमिति वदामः। वृद्धिरादेच् इति योगं तं सूत्रम् इत्यपि वदामः। एवमस्ति स्थितिः। त्यज्यताम्। इदानीम् अत्र व्याकरणमित्यस्य कः अर्थः इति प्रश्नः। सूत्रं व्याकरणम् इत्युक्ते अष्टाध्यायी विद्यते किल, तदेव सूत्रं, तदेव लक्षणं विद्यते। एवञ्च लक्षणम्, अष्टाध्यायी, सूत्रम् इति एतत् सर्वं समानमेव, समानार्थकाः एव एते शब्दाः। तर्हि व्याकरणम् इति कं निर्दिशति इति पृष्टे सूत्रमेव निर्दिशति। सूत्रस्य व्याकरणम् इति नाम। सूत्रं व्याकरणं। ततः आक्षेपः। सूत्रे व्याकरणे षष्ट्यर्थः अनुपपन्नः। सूत्रं नाम लक्षणं। लक्षणं सूत्रम् अष्टाध्यायी एव व्याकरणम् इति यदि स्वीकुर्मः तर्हि कश्चन प्रयोगः न उपपद्यते, अनुपपन्नः। कः प्रयोगः? षष्ठीप्रयोगः। सूत्रे व्याकरणे षष्ट्यर्थः न उपपद्यते। व्याकरणस्य सूत्रं कश्चन पृच्छति, वृद्धिरादीच् इति एतत् किम् इति पृच्छति। तदानीम् अन्यः वदति एतत् व्याकरणस्य सूत्रम् इति वदति। पश्यतु, इदानीम् इतः पूर्वं व्याकरणम् इत्युक्ते सूत्रम् इत्येव अर्थः इति सिद्धान्तितम्। इतः पूर्वं यदि व्याकरणम् इत्युक्ते एव सूत्रम् इति अर्थः, तर्हि व्याकरणस्य सूत्रम् इति तावत् पृथक् पृथक् निर्देशः नैव भवति। षष्ठी विभक्तिः कदा भवति इति पृष्टे यदा द्वौ पदार्थौ स्तः, भिन्नभिन्नौ स्तः, तयोः उभयोः पदार्थयोः मध्ये यदा सम्बन्धः अस्ति तदानीं तादृशसम्बन्धं बोधयितुमेव षष्ठी विभक्तिः भवति। सम्बन्धः दृष्टः इत्युक्ते सम्बन्धः द्वयोर्मध्ये विद्यमानः स्यात्, उभयत्र विद्यमानः स्यात्। इदानीं व्याकरणस्य सूत्रम् इति लोकप्रयोगः विद्यते। अयं प्रयोगः अत्र षष्ठी विद्यते व्याकरणस्य इति। षष्ठी कदा उपपद्यते इति पृष्टे व्याकरणं भिन्नं स्यात्, सूत्रं भिन्नं स्यात्, उभयोर्मध्ये केवलं सम्बन्धः स्यात्, तदानीमेव व्याकरणस्य सूत्रम् इति अयं प्रयोगः उपपद्यते। अयं प्रयोगः लोके अस्ति।
त्वया तावत् किमुक्तं व्याकरणम् इत्युक्ते एव सूत्रम् इत्यर्थः इति उक्तं तथा अङ्गीकृते एवं तावत् षष्ट्यर्थः न उपपद्यते व्याकरणस्य सूत्रे व्याकरणे षष्ट्यर्थः न उपपद्यते व्याकरणस्य सूत्रम् इति किं तत् अन्यत् सूत्रात् व्याकरणं यस्य अधः सूत्रं स्यात् सूत्रापेक्षया अन्यत् किञ्चित् स्यात् व्याकरणशब्दवाच्यत्वेन अन्यत् किञ्चित् स्यात् तस्य अवयवः स्यात् इदं सूत्रं तदानीमेव अयं प्रयोगः सङ्गच्छते परन्तु तादृशः कश्चन नास्ति त्वदुक्त्यनुसारेण एवं च अस्याम् अवस्थायां षष्ट्यर्थः न उपपद्यते एवं च सः प्रयोगः यदि उपपद्येत तर्हि सूत्रशब्दस्य व्याकरणशब्दस्य सूत्रम् इत्यर्थः न अङ्गीकर्तव्यः इत्याक्षेपः किं तदन्यत् सूत्रात् व्याकरणं यस्यादः सूत्रं स्यात् इति तदनन्तरम् एकः आक्षेपः द्वितीयः आक्षेपः शब्द अप्रतिपत्तिः इदानीं शब्दानां प्रतिपत्तिः ज्ञानं न भवति कदा व्याकरणम् इत्युक्ते सूत्रमेव व्याकरणम् इत्युक्ते लक्षणमेव व्याकरणम् अष्टाध्यायी एव व्याकरणम् इति अङ्गीकुर्मः तर्हि शब्दानां ज्ञानं न भवति शब्दानां च अप्रतिपत्तिः प्राप्नोति किं कथं प्रयोगः अस्ति व्याकरणात् शब्दान् प्रतिपद्यामहे वयं सर्वे व्याकरणात् शब्दान् जानीमः इति अस्ति इदानीं व्याकरणशब्दस्य यदि सूत्रम् इत्येव अर्थः तर्हि सूत्रात् शब्दान् जानीमः इत्यर्थः किं केवलं सूत्रात् शब्दान् जानीमः न केवलं सूत्रं पठित्वा कोऽपि साधुशब्दान् ज्ञातुं न पारयति व्याकरणात् शब्दान् प्रतिपद्यामहे इति न हि सूत्रतः एव शब्दान् प्रतिपद्यन्ते जनाः किं तर्हि व्याख्यानतश्च वृद्धिरादेच् इत्युक्ते केवलं वृद्धिरेचि वा भवतु वृद्धिरादेच् वा भवतु केवलं पुनः पुनः यदि पठामः तर्हि ज्ञानं न भवति सूत्रार्थं नावगच्छामः तर्हि साधुशब्दज्ञानमपि न भवति परन्तु व्याख्यानम् अपि अस्माभिः पठितव्यम् एवञ्च व्याख्यानतश्च सूत्रं व्याख्यानम् इत्येतत् सर्वं पठित्वा एव शब्दानां प्रतिपत्तिः भवति अतः व्याकरणस्य केवलं सूत्रमिति यदि अर्थः तर्हि शब्द अप्रतिपत्तिः किं तर्हि व्याख्यानतश्च ननु व्याख्यानम् इति वदसि किल व्याख्यानं नाम किं वृद्धिरादेच् इति विद्यते सूत्रस्वरूपं वृद्धिः आत् ऐच् इति एतदेव किल व्याख्यानम् इति प्रत्याक्षेपः आक्षेपबाधकभाष्यं ननु च तदेव सूत्रं विगृहीतं व्याख्यानं भवति सूत्रं यदा विगृहीतं सूत्रस्य यदा तावद् विग्रहवाक्यं प्रदर्शयामः तर्हि तदेव व्याख्यानम् अन्यत् किम् इति पृच्छति तदानीं पुनः सः वदति किं केवलं वृद्धिः आत् ऐच् इत्युक्ते एतदेव अलं वा यदि विग्रहं कुर्मः तर्हि तेनैव अर्थज्ञानं भवति वा न भवति न केवलं चर्चापदानि व्याख्यानं चर्चापदं नाम तत्र पृथक् कृत्य कथनं वृद्धिरादेच् वृद्धिः आत् ऐच् इति चर्चापदानि न व्याख्यानम् इत्युच्यते किं तर्हि व्याख्यानम् इत्युक्ते चर्चा अपि कर्तव्या इत्युक्ते पृथक्करणं कर्तव्यं तदनन्तरम् उदाहरणं देयं प्रत्युदाहरणं देयम् अध्याहारः कर्तव्यः अन्यत् बहु अस्ति तत्सर्वं मिलित्वा एव व्याख्यानं भवति एवञ्च सूत्रमेव व्याख्यानम् इति कथनं तावत् न उचितम् एवञ्च सः दोषः तदवस्थः एव सः दोषः तत्रैव तिष्ठति कः दोषः व्याकरणात् शब्दान् प्रतिपद्यामहे इति प्रयोगः अस्ति व्याकरणस्य शब्दस्य सूत्रमिति यदि अर्थः तर्हि केवलं सूत्रादेव शब्दानां ज्ञानं भवति इति भवति परन्तु तथा नास्ति व्याख्यानतश्च शब्दानां प्रतिपत्तिः भवति अतः व्याकरणशब्दस्य केवलं सूत्रम् इति अर्थस्वीकारः अनुचितः द्वितीयः दोषः तदनन्तरं तर्हि अस्मिन् पक्षे दोषद्वयं प्रदर्शितं कस्मिन् पक्षे व्याकरणम् इत्यस्य केवलं सूत्रम् इति स्वीकारे दोषद्वयं तर्हि द्वितीयपक्षः एवं तर्हि शब्दः नाम लक्ष्यं सूत्रं नाम लक्षणं शब्दः नाम लक्ष्यं शब्दः व्याकरणम् इत्युक्ते इदानीं गौः इति शब्दः विद्यते गोतो नीति इति सूत्रं विद्यते
प्रथमपक्षे व्याकरणम् इति गोतोनिति सूत्रमेव व्याकरणम् इत्यर्थः। द्वितीयपक्षे तावत् गौः इति प्रयोगे विद्यमानः लक्ष्यभूतः शब्दः एव व्याकरणं तथा स्वीकुर्मः। एवं तर्हि शब्दः शब्दे ल्युडर्थः तदानीमपि दोषः। इदानीं व्याकरणं नाम अस्मिन् पक्षे व्याकरणं नाम किं शब्दः। तर्हि व्याकरण इति शब्दे ल्युट् प्रत्ययः न उपपद्यते, ल्युट् प्रत्ययस्य अर्थः न उपपद्यते। किम् उच्यते ननु व्याकरणम् इत्यत्र ल्युट् प्रत्ययस्य करणमर्थः इति इतः पूर्वं दृष्टं किल। कथं तस्य विग्रहः व्याक्रियन्ते शब्दाः अनेन इति व्याकरणं। व्याक्रियन्ते इत्युक्ते व्याक्रिया इति एका क्रिया। व्याक्रिया नाम का इत्युक्ते प्रकृतिप्रत्ययविभागकरणं विभागीकरणं प्रकृतिप्रत्ययविवेचनम् इति एका क्रिया। तस्यां क्रियायां यः करणं विद्यते स एव व्याकरणम् इति व्याकरणम् इत्यत्र विद्यमानस्य लुट् प्रत्ययस्य करणमर्थः। इदानीं व्याकरणम् इत्यस्य कः अर्थः शब्दः अर्थः इति त्वया उक्तं। किं शब्देन शब्दाः व्याक्रियन्ते वा। व्याक्रियन्ते शब्दाः अनेन इत्युक्ते शब्दाः कोऽपि शब्दः इदानीं रामशब्दः अस्तु राम इति अयं शब्दः व्याक्रियते इत्युक्ते राम इति प्रकृतिः विसर्गः प्रत्ययः इत्येवं तावत् विवेकज्ञानं भवति। केन भवति शब्देन भवति। रामः इति शब्देनैव एवं प्रकृतिप्रत्ययविभागज्ञानं भवति वा न भवति। तद्वदति शब्दे ल्युडर्थः। यदि शब्दः व्याकरणं ल्युडर्थः नोपपद्यते व्याक्रियन्ते शब्दाः अनेन इति व्याकरणं न हि शब्देन व्याक्रियन्ते शब्देन किञ्चित् व्याक्रियते इत्युक्ते येन केनापि शब्देन अन्यः शब्दः न व्याक्रियते। येन केनापि लक्ष्येन इति स्वीक्रियताम्। अन्येन लक्ष्येन लक्ष्यान्तरं न व्याक्रियते अथवा तेनैव लक्ष्येन तदेव लक्ष्यमपि न व्याक्रियते। न हि शब्देन किञ्चित् व्याक्रियते तर्हि केन व्याक्रियते नाम प्रकृतिप्रत्यय तत्र विवेचनं भवति इत्यर्थः। केन तर्हि सूत्रेण इत्युक्ते लक्षणेन एव लक्ष्यानां व्याकृतिः भवति। तर्हि शब्दः व्याकरणम् इति पक्षे एकः दोषः। द्वितीयः दोषः भवे च तद्धितः। इदानीं तत्र भवः इति एकं सूत्रं तस्मिन् अर्थे तद्धितप्रत्ययः प्रयुज्यते। सोऽपि प्रयोगः तादृशभवार्थकतद्धितप्रत्ययप्रयोगः अनुपपन्नः कदा सूत्रशब्दस्य यदा शब्दः इत्यर्थः। कथम् इत्युक्ते इदानीम् अस्माभिः उक्तं वृद्धिरादेच् इति अयम् एकः योगः अदेङ्गुणः इति एकः योगः। अयं कीदृशः योगः इति पृष्टे वैयाकरणः योगः इति प्रयोगः अस्ति। वृद्धिरादेच् इति वैयाकरणः योगः अदेङ्गुणः इति वैयाकरणः योगः इको गुणवृद्धि इति वैयाकरणः योगः इति व्यवहारः। तत्र वैयाकरणशब्दस्य कः अर्थः इति पृष्टे व्याकरणे भवः योगः वैयाकरणः। तत्र व्याकरणे इत्यत्र व्याकरणशब्दस्य कः अर्थः सम्पूर्णसूत्रम् इति यदि अर्थं स्वीकुर्मः तर्हि साधु। सम्पूर्णसूत्रम् इत्युक्ते अष्टाध्यायी एव व्याकरणं। तत्र भवः तस्मिन् सूत्रे विद्यमानः योगः वैयाकरणः कः वृद्धिरादेच् इत्ययम् एकः वैयाकरणः योगः इत्येवं व्यवहारः अस्ति। इदानीं किमुक्तं भवता व्याकरणशब्दस्य शब्दः अर्थः इत्युक्तं। तर्हि शब्दः नाम लक्ष्यं किं वृद्धिरादेच् इति अयं योगः लक्ष्ये शब्दे अस्ति वा सः न। सः योगः सूत्रे एव अस्ति न लक्षणे एव अस्ति न तु लक्ष्ये। एवञ्च व्याकरणशब्दस्य लक्ष्यमिति यदि अर्थः तदानीं भवार्थकतद्धितप्रयोगः अनुपपन्नः स्यात्। भवे च तद्धितः नोपपद्यते व्याकरणे भवः योगः वैयाकरणः इति न हि शब्दे भवः योगः क्व तर्हि सूत्रे भवः। द्वितीयः दोषः। तृतीयः प्रोक्तादयश्च तद्धिताः। इदानीं तेन प्रोक्तम् इति विद्यते। तेन प्रोक्तम् इति सूत्रं तस्मिन् अर्थे केचन तद्धितप्रत्ययाः तेपि प्रत्ययाः न उपपद्यन्ते कदा व्याकरणशब्दस्य लक्ष्यं शब्दः इति यदि अर्थं स्वीकुर्मः तर्हि केते प्रयोगाः इदानीं पाणिनिना प्रोक्तं पाणिनीयं भाष्यकारः पाणिनीयम् इति निर्दिशति। पाणिनिना प्रोक्तं व्याकरणं पाणिनीयं पाणिनिना प्रोक्तं
काशकृत्सेन प्रोक्तं व्याकरणं काशकृत्स्नम् इति उक्तं। तत्र सर्वत्र पाणिनीयम् इति एकं स्वीकुर्मः। पाणिनिना प्रोक्तं पाणिनीयम् इति विद्यते किल। तत्र प्रोक्तार्थे यः तद्धितप्रत्ययः किं प्रोक्तम् इति पृष्टे व्याकरणं प्रोक्तं। पाणिनिना प्रोक्तं पाणिनीयं व्याकरणम्। इदानीं व्याकरणशब्देन त्वया कः गृह्यते इत्युक्ते शब्दः गृह्यते। शब्दः नाम लक्ष्यं। किं पाणिनिः लक्ष्यम् उक्तवान् वा, गौः रामः इत्यादि शब्दान् पठितवान् वा न, परन्तु सूत्रमेव पठितवान्। इदानीं मम पाणिनीयम् इत्यत्र पाणिनीयशब्देन पाणिनीयं सूत्रम् इष्टम्। एवञ्च व्याकरणशब्दस्य शब्दः इति यदि अर्थं स्वीकुर्मः तर्हि पाणिनीयम् इति तत्र प्रोक्तार्थे तद्धितप्रत्ययः न उपपद्यते। काशकृत्स्नो वा भवतु पाणिनिः वा भवतु, एतैः सर्वैः अपि सूत्रमेव प्रोक्तं, न तु शब्दः प्रोक्तः। प्रोक्तादयश्च तद्धिताः नोपपद्यन्ते। पाणिनिना प्रोक्तं पाणिनीयम् आपिशलं तत्र आपिशलेन प्रोक्तम् आपिशलम् इत्यपि काशकृत्स्नम् इति। न हि पाणिनिना शब्दाः प्रोक्ताः। किं तर्हि सूत्रं। तर्हि दोषत्रयं समाप्तं। प्रथमपक्षे दोषद्वयं, तृतीयपक्षे दोषत्रयं भवतु। इदानीं द्वितीयपक्षे दोषत्रयम् उक्तं किल। वस्तुतः दोषद्वयमेव वक्तुम् उचितम् इति पृच्छति, आक्षिपति। किं पृच्छति ननु तत्र भवे च तद्धितः इति सोऽपि तद्धित भवार्थकः तद्धितप्रत्ययः। प्रोक्तादयश्च तद्धिताः इति एते अपि प्रोक्ताद्यर्थे तद्धिताः। तत्र प्रोक्तादयः इत्यत्र आदिशब्दः विद्यते। आदिशब्देन प्रोक्तादयः इत्यत्र आदिशब्देन प्रोक्तादयः इत्युक्ते एव तेन प्रोक्तम् इत्यपि स्वीकर्तुं शक्नुमः। तदपि तत्र भवः इति तादृशसूत्राण्यपि स्वीकर्तुं शक्नुमः। किमर्थं पृथक् पृथक् उच्यते। प्रोक्तादयश्च तद्धिताः इत्युक्ते पाणिनिना प्रोक्तं पाणिनीयम् इति प्रोक्तार्थे एते प्रयोगाः न उपपद्यन्ते। तत्र वैयाकरणः योगः इति अयमपि प्रयोगः नोपपद्यते इति मिलित्वा एते तद्धितप्रयोगाः नोपपद्यन्ते इति एवं मिलित्वा द्वितीयदोषत्वेन वक्तुं शक्नोति किल आचार्यः। कः आचार्यः? तत्र महर्षि कात्यायनः वक्तुं शक्नुवन्ति किल आचार्याः। किमर्थं पृथक् पृथक् उक्तवन्तः इति पृच्छति। किमर्थम् इदम् उभयम् उच्यते। भवे प्रोक्तादयश्च तद्धिताः इति न प्रोक्तादयश्च तद्धिताः इत्येव भवेपि तद्धितः चोदितः स्यात्। प्रोक्तादयः इत्युक्ते तदेव अलं किल इति। तस्य समाधानं किमर्थं तथा तत्र दोषद्वयं पृथक् पृथक् किमर्थं प्रदर्शितम् इति तत्र समाधानं। पुरस्तात् इदम् आचार्येण दृष्टं वदति आचार्यः इति कात्यायनः। महर्षि कात्यायनः प्रथमं दृष्टवान् व्याकरणशब्दस्य शब्दः इति यदि अर्थं स्वीकुर्मः तदानीं भवार्थकतद्धितप्रयोगः न उपपन्नः इति प्रथमं तेन विचारः कृतः। तस्य दृष्टिपथम् आगतम्। अतः प्रथमं तद्विषये एकं वार्तिकं लिखितवान्। तदनन्तरं किञ्चित् आलोचनां कृतवान्। तदानीमेव ज्ञातं तेन आचार्येण प्रोक्तादयश्च तद्धिताः नोपलभ्यन्ते इति। तदनन्तरं तदपि तत्र आयोजितवान्। एवञ्च एकवारं लिखितं पुनः तस्य परिवर्तनं कर्तुं शक्नोति वा आचार्यः। अतः तथैव त्यक्तं। वस्तुतः मिलित्वा एक एव दोषः इतिवत् निर्दिशति भाष्यकारः। पुरस्तादिदम् आचार्येण दृष्टं भवे च तद्धितः इति तत् पठितं। तत उत्तरकालम् इदं दृष्टं प्रोक्तादयश्च तद्धिताः इति तदपि पठितं। न च इदानीम् आचार्याः सूत्राणि कृत्वा, सूत्राणि इत्युक्ते वार्तिकं सूत्रत्वेन निर्दिशति, सूत्राणि कृत्वा निवर्तयन्ति। सूत्राणि कृत्वा तावत् पुनः तेषां निवर्तनम् इत्युक्ते तेषां तावत् प्रत्याख्यानं कर्तुं न शक्नोति इति भवतु। इदानीं व्याकरणशब्दस्य शब्दः अर्थः इति पक्षे कः दोषः? शब्देन शब्दः न व्याक्रियते अपि तु सूत्रेणैव व्याक्रियते इति उक्तं किल। तस्मिन् पक्षे कञ्चन दोषं प्रदर्शयति इत्युक्ते सः पक्षः एव मास्तु इति। अयं तावत् अदोषः। शब्दे ल्युडर्थः इति अयं न दोषः। किम् उक्तं त्वया? तत्र व्याकरणम् इत्यत्र ल्युट् प्रत्ययः श्रूयते। ल्युट् प्रत्ययस्य करणम् इति अर्थः तत्र प्रकृत्यप्रत्ययविवेचन
क्रियायां तत्र शब्दः करणं भवितुं नार्हति इति त्वया उक्तं किल। तव कः विश्वासः, किम् अभिमानम् इति पृष्टे ल्युट् प्रत्ययः केवलं करणार्थे एव विद्यते, केवलम् अधिकरणार्थे एव विद्यते इति तव विश्वासः। तथा न, ल्युट् प्रत्ययः अन्यस्मिन् अपि अर्थे भवितुम् अर्हति। एवञ्च व्याकरणम् इत्यत्र सः वस्तुतः करणार्थे एव प्रयुक्तः इति निश्चित्य एव त्वया एवं प्रश्नः क्रियते, एवं दोषारोपणं क्रियते शब्दे ल्युडर्थः इति। किम् अवश्यं सः करणार्थे एव स्याद्वा, अर्थान्तरेपि भवितुम् अर्हति किल इति सः पृच्छति। अयं तावद् अदोषः यदुच्यते शब्दे ल्युडर्थः इति, न अवश्यं करणाधिकरणयोः एव ल्युट् विधीयते। किं तर्हि अन्येष्वपि कारकेषु प्रमाणं किं, कृत्यल्युटो बहुलम् इति विद्यते। अतः कृत्यप्रत्ययाः ल्युट् प्रत्ययश्च बहुलम् इत्युक्ते विविध अर्थेषु भवन्ति इत्यर्थः। तत् प्रदर्शयति तद्यथा प्रस्कन्दनं प्रपतनम् इति। तदानीं प्रस्कन्दनम् इत्यत्र अन इति लुट् प्रत्ययः श्रूयते, प्रपतनम् इति अन इति श्रूयते। तत्र प्रपतति अस्माति इति प्रपतनम् इति तत्र लुट् प्रत्ययः अपादानय अर्थे विद्यते प्रस्कन्दनम् इत्यत्रापि। स्कन्दते अस्मात् इति, एवञ्च यस्मात् स्कन्दनं भवति, यस्मात् प्रपतनं भवति, तस्य अपादानभूतस्य अवधिभूतस्य पदार्थस्य किं नाम, प्रस्कन्दनं प्रपतनम् इति नाम। एवम् अन्येष्वपि दृश्यते। तर्हि किमर्थं व्याकरणम् इत्यत्र ल्युट् प्रत्ययः करणार्थे एव प्रयुक्तः इति निश्चित्य शब्दे ल्युडर्थः इति किमर्थं त्वया पृष्टम् इति। एवञ्च तादृश उपक्रमः एव असाधुः इति प्रथमम् उक्त्वा, तदनन्तरम् अथवा अयं ल्युडर्थे एव भवतु नाम तदानीमपि दोषः नास्ति। त्वया किम् उक्तं, शब्देन शब्दः न व्याक्रियते इति उक्तं किल। न, शब्देन शब्दः व्याक्रियते, व्याकृतुं शक्नोति शब्दः। एकः शब्दः अन्यं शब्दं व्याकर्तुं शक्नोति। अत्र व्याकरणं नाम पृथक्करणं, पृथक्करणं नाम असाधुशब्देभ्यः साधुशब्दानां तावत् पृथक्करणं, पृथक्कृत्य ज्ञानं तद्भवति। यथा गौः इति वदति, एवञ्च अयं गौः इति शब्दः, अयं शब्दः किं करोति, गौः इति शब्दः इति उपदेशे कृते अयमेव साधुशब्दः, एतद् भिन्नाः सर्वेपि शब्दाः असाधवः इति असाधुशब्देभ्यः पृथक्कृत्य आत्मानं प्रदर्शयति, साधुत्वेन प्रदर्शयति। एवञ्च अयम् एकः एव शब्दः व्याकरणक्रियायां करणं भवति। व्याकरणं नाम असाधुशब्देभ्यः साधुशब्दस्य पृथक्करणं। तादृशपृथक्करणक्रियायाम् अयं गौः इति शब्दः करणं भवति। एवञ्च तत् सम्भवति शब्दे ल्युडर्थः इति अयं पक्षः, अस्मिन् पक्षे दोषः नास्ति इति। अथवा शब्दैरपि शब्दाः व्याक्रियन्ते, तद्यथा गौः इत्युक्ते सर्वे सन्देहाः निवर्तन्ते, नाश्वः न गर्दभः इति। तर्हि एवञ्च अन्यः गौः इत्युक्ते तत् सन्देहाः निवर्तन्ते किल, न अश्वः न गर्दभः इति। एवञ्च शब्दोपि व्याकृतिक्रियायां करणं भवितुम् अर्हति इति एकं प्रदर्शयति। एवञ्च एकः दोषः अवशिष्टः, भवे च तद्धितः प्रोक्तादयश्च तद्धिताः इति अस्मिन् पक्षे। व्याकरणशब्दस्य शब्दः इति यदि अर्थं स्वीकुर्मः तर्हि द्वौ दोषौ अथवा एकः दोषः। व्याकरणशब्दस्य लक्षणम् इति यदि अङ्गीकुर्मः तदानीं तावत् दोषद्वयम् इति अस्ति। एवं तर्हि एवञ्च उभयत्र दोषः, लक्ष्यलक्षणे व्याकरणं, तर्हि लक्ष्यं नाम शब्दः, लक्षणं नाम सूत्रम्, एतदुभयं मिलित्वा व्याकरणम् इति वदामः, तदानीं दोषः नास्ति इति समनन्तरपक्षः। अनन्तरं पश्यामः। श्रीगुरुभ्यो नमः।